सरस्वत्यै नमो नमः। महाधरतिमावाहयामि स्थापयामि पूजयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। दक्षिणामूर्तये नमो नमः। आवाहयामि स्थापयामि पूजयामि औपचारिकस्नानं समर्पयामि। सकलदेवताये नमो नमः। औपचारिकस्नानं समर्पयामि। कलशेषु महाविष्णुमावाहयामि। तं विष्णुचक्रमे धृतादेवतं समूढमस्य पाकं सुरे विष्णुमावाहयामि स्थापयामि पूजयामि। महादेव्ये च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मीमावाहयामि स्थापयामि पूजयामि अध्येवता प्रत्ययदेवता सहिता सकलदेवतामावाहयामि स्थापयामि पूजयामि। ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनं परिकल्पयामि। सुवर्णनवरत्नाकजदिंहासनं समर्पयामि। पादयोः पाड्यं हस्तयोर्घ्यं नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामत विक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेवच जनार्दन पद्मनाभ जलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानंद गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेव कवचं सर्वदेव शिखामणिः इति कीर्तितं यस्य विष्णोर्वदिते सुतः त्रिकाले पटे नित्यं पापं तस्य न विद्यते राजद्वारे पटे अद्घोरे संग्रामे ऋभुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदनॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः। नानाविधपरिमलपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि। हरिणीं सुवर्णरतदश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आवह जातवेदो लक्ष्मीं मनभगामिनीं यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीं वह्वये श्रीर्मा देवी जुजदा सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वह्वये श्रियं चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनश्चदां ताम्रणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः शबलानि तपसानदन्तमायान्दरायाश्च बाह्या अलक्ष्मी उपहितमां देवतगः कीर्तिश्च मणिना सह राजर्भूतास्मि रास्मेऽस्मिन् कीर्त्यमद्यं ददातु मे क्षिप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्यं च सर्वान्निन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीषिणी ईश्वरे गुं सर्वभूतानां त्वामिहो वक्वये श्रियं गोदिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यः समयि श्रीशयदां यदः प्रजाभूतामहि सम्भवकर्दमा श्रियं भाजय मे कुले मातरं पद्ममालिनी आपर्षन्तु दिग्धानि जिक्लेदव समे गृहे निज देवी मातरं श्रियं वासय मे कुले
आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मये लक्ष्मीं जातवेदो ममावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मये लक्ष्मीं जातवेदो ममावः तां आवह जातवेद लक्ष्मीमनपगामिनीं हिरण्यं यस्यां हिरण्यं प्रभूतं गावो दास्याश्वान् विन्ध्येयं वरुजानः यश्च चिप्रगतो भूत्वा जुहुजा दाज्यमन्वहं पञ्चदशञ्जात्रिकामः सततं जपेद अश्वधायीत गोदायि धनधायि महाधने धनं मे जुजदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तिष्वाधिकवेरतुं प्रजानां पवसि माता आयुष्मन्तं करोतु मा न क्रोध न जमात्सर्यन्न लभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु देवि भावरिदिवो अभ्रस्य विद्युताः रोहन् जयेन्द्रैर्मणगणयुतैः स्नापिता हेमकुम्भैः नित्यं तावत्महस्ता मम सुहे सर्वमाङ्गल्ययुक्ता शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्ताम् बालार्कगौरिप्रतिभां त्रिनेत्रां भजेऽहम्बां जगदीश्वरेन्दा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् भवे भवेनाथ भवे भवस्वमान् बहोद्भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वे